ఉత్సవంలో పాల్గొన్న భక్తులందరూ కూడా సంకల్పం చెప్పుకోవాల్సింది. నేను చెప్పిన విధంగా అందరూ తిరిగి చెప్పవలను. శ్రీ గురుభ్యో నమః. శ్రియః కాంతాయ కళ్యాణ నిదగే నిదగేర్తినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్న ఉపశాంతగే. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య శ్రీ మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భారతవర్షే భరతఖండే సఖాప్తే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాస స్వామినః దివ్య సన్నిధౌ అస్మిన్ దేశే వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ శ్రీనివాస స్వామినః ప్రీత్యర్థం మమ గోత్రోద్భవస్య. భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య, ఇప్పుడు మీ యొక్క పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య, ఇప్పుడు మీ యొక్క భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం, ఇప్పుడు కుటుంబ సభ్యుల పేర్లు మీ యొక్క కోరికలను ప్రార్థనలను స్వామివారికి విన్నవించుకోవాలి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం ఇష్ట కామ్యార్థ సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః కరుణాకటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమినీలా సమేతస్య శ్రీ శ్రీనివాస స్వామినః కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే. సర్వం శ్రీ శ్రీనివాసార్పణమస్తు.
शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते देङ्ग्रियकं स्मरामि श्रौतस्मार्तादिकं कर्मणि किलं येन सूत्रं तस्मै समस्तवेदार्थवदे विकनसे नमः श्रीलक्ष्मीवल्लभारम्भां विकनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन्ध्यात्मा भगवत्कर्म करिष्यामि तद्भगवान् नितां प्राणानागम्याम् अस्यां श्रुतो श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीविदगलाण्डकोटि ब्रह्माण्डनायकस्य शेषाचलनिवासिनः श्रीभूमनीलासमेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्रीवैकान्तभगवच्छास्त्रोक्तमार्गेण लोककल्याणार्थक्रियमाणवैवाहिकमहोत्सवकर्माङ्गं सद्योङ्कर्माङ्गं रक्षाबन्धनकर्माङ्गमुपासनाग्नौ आघारकर्माङ्गं माङ्गल्यानकर्माङ्गं प्रधानहोमकर्माङ्गं राजहोमकर्माङ्गं सर्वोपकरणशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावाचनं करिष्ये आदौ विश्वक्सेनाराधनं करिष्ये तदङ्गं करकाराधनं करिष्ये ओं धारायुक्तसुसमानशेषो सरत्सरित्सु परिपूरितेषु अपोऽपि गणन् प्रतिपादेषु रत्ताकं सुरकं शर्म इदमापस्यवा श्रुतमा शान्ता शान्ततमा शुभा श्रुतमा पूता पुततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्मपवित्रेण पूता सूर्यस्य रश्मिभिः ओं एते शतं वरुणगे सहस्रं विघ्निया पाशा तथा पुरुत्रा तेभ्यो नदसदोदश विश्वे देवा अमुञ्चन्दमरदस्वस्य करके पाञ्चभूतिकमवाहयामि जले वरुणमवाहयामि प्रथे समवाहयामि रक्तान् मृदमवाहयामि जलस्पतिमवाहयामि वरुणाग्रमः इदमासनम् वरुणाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि वरुणाग्रमः पुण्यपुष्पैः पूजयामि वरुणाग्रमः गुरोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं प्रजापतिं शृङ्गकेतं सुपुष्परदवाहनम् ओमाग्नेयोगस्मात् उजामहे ता विश्वे सदात्तं महितो निशम्भो ॐ वैराजन्ते सुनिदत्तां प्रैषामदीशो बुधानामनादिः यामे दस्तां दिनितां ददातु पद्माकारमण्डले ॐ विषक्सेनमवाहयामि शान्तमवाहयामि हरमवाहयामि अमितमवाहयामि नित्यानपायिनमवाहयामि तत्पत्नीं सूत्रवतीमवाहयामि वामे जयामवाहयामि विश्वक्सेनाग्रमः इदमासनं विश्वक्सेनाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाग्रमः पुण्यपुष्पैः पूजयामि विश्वक्सेनाग्रमः गुरोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि भगवद्गीतानुज्ञातः सुपुण्यां वाचयिष्ये वाचतां सुपुण्याहं करोमि कुरुष्मासु सुधप्रोक्षितं मस्तो प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादीतगः शुभानि वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादीतगः शुभानि वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादीतगः शुभानि वर्धन्तां शुभानि ॐ मतो देवा अवन्तनागतो विष्णुविचक्रमे पृथिव्या सप्तदाभिः युतं विष्णुविचक्रमे त्रेधानदे समोढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः तो धर्माणि धारयन् विष्णोः कर्माणि पश्यति गतो पदानि पस्पते इन्द्रस्य गजस्सका तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवि वचक्षुरावतं तद्विप्रासो विपण्यवो जाग्रवाकं वस्यविन्दते विष्णोर्यत्परमं पदं भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षविजत्राः स्तरेरङ्गे एतष्टवाकं सस्तनो विर्वशेम देवगितं गदागो हतमिण्डसरतो अन्तिदेवागत्रानश्चक्राजरसं तनूनां पुत्रा सो यत्र पितरो भवन्ति मानो मद्यारिषता गुर्गन्तोः अतिथ्योऽन्तरिक्षमधिर्माता सविता सपुत्रः विश्वे देवा अतिथिपञ्चजनामैतज्जलवृदित्तं यत्पुण्यं नक्षत्रं यदा वै सूर्य उदेति अथ नक्षत्रण्णैति यावत् सूर्यो गच्छेत् यत्र गण्यं पश्येत् तावत् गुर्वीत यत्कारी स्यात् पुण्यः एव कुरुते प्राणानागम्य अस्यां श्रुतौ सिंहासनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्यां भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु पुण्यां भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो रुद्रस्वास्तु न पूषा विश्ववेदाः स्वस्ति नस्ताक्षोरिष्णुर्ददातु प्राणानागम्य अस्यां श्रुतौ
वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्यामस्ते भवन्तो ब्रवन्तो कर्मणे स्वस्ति पुण्यामस्ते भवन्तो ब्रवन्तो कर्मणे स्वस्ति पुण्यामस्ते भवन्तो ब्रवन्तो कर्मणे स्वस्ति हृद्यास्महत्ये नमसोमसद्या मित्तन्नमदगन्नो अस्तु अनुराधान् विषावर्धगन्तः हतञ्जीवनदस्वीराः प्राणानागम्य अस्यां श्रोतौ श्रीनिवासः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्याहमृद्धि भवन्तो ब्रवन्तो कर्मर्जितां पुण्याहमृद्धिं भवन्तो ब्रवन्तो कर्मर्जितां पुण्याहमृद्धिं भवन्तो ब्रवन्तो कर्मर्जितां वृद्धिः समृद्धिः पुण्याहं समृद्धिः ओमापोगिष्टामघोभवस्तानभूर्जसातनाम् आपो जनगता जनः पवमानस्वर्जनः पवित्रविदर्शनिः यः पोतास पुनातमां पुनन्तु महादेव जनाः पुनन्तमनबोधिका पुनन्त विश्व आगवः चदवेद पवित्रवत् पवित्रेण पुनाहिमां शुक्रेण देवतीत्युतो अग्ने कृत्वा क्रतो कुम्भृणो यत्ते पवित्रमुक्षुषे अग्नेवतमन्तरां ब्रह्मतेन पुणीमहे उभाभ्यां देवसवितः पवित्रेण सवेण च इदं ब्रह्म पुणीमहे वैश्वदेवी पुणते दैव्याघात् ह्यस्यै बक्वे स्तनववीतपृष्ठाः त्यगाधुतमाद्येषो वयज्ञस्यापदगौरगीनां वैश्वानरोऽस्विर्मा पुणातो पादप्राणेणे शिरोमगो भूः या वा पृथिवी पयसापयोभिः वृतावरी यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः वरजिष्टैर्देवन्नभिः अग्ने दक्षैः पुनाहिमां येन देवा पुनतां येनापो दिव्यङ्गदां तेन दिव्येण ब्रह्मणा इदं ब्रह्म पुणीमहे यः पावमानी रत्येति ऋतभिस्सम्मृतकम्बसं सर्वकं सभूतमश्नाति सवितं मातरिश्वना पावमानीर्यो अद्येति ऋतभिस्सम्मृतकम्बसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मदोदकं पावमानी स्वश्चगनी ऋतुगाही पयस्वती ऋतभिस्सम्मृतोरसः ब्राह्मणे शब्दकं विदं पावमानीर्दिशन्तनः इमं लोकमदो अमं कामान् समर्दगन्तनः देवैः समावृताः पावमानी स्वश्चगनी सुदुगाही कृतश्चनः ऋतभिस्सम्मृतोरसः ब्राह्मणे शब्दकं विदं येन देवा पवित्रेण आत्मानं प्रणते सदा ऋणसहस्रधारेण अवमान्यः प्रणन्तु मां प्राजापत्यं पवित्रं ततोद्यामगं हिरण्मयं तेन ब्रह्मविदोभयं भूतं ब्रह्म पुणीमहे इन्द्रस्सु नीति सखमा पुनातो सोमस्त्वस्यावरुणः समीच्या यमो राजा प्रवृणाभिः पुनातमान् चतवेदामोर्जगञ्चा पुनातो तच्छम्यो रावृणीमहे गातुं विज्ञागान् गातुं विज्ञपतगे दैवी सुस्थिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातभेषजं षण्णो अस्तुद्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 प्राच्यां दिशदेवार्तजो मार्जगन्तां दक्षिणागां दिशिमाषा पितरो मार्जगन्तां प्रतीच्यां दिशिकृषा पशवो मार्जगन्तामुदीच्यां दिस्यापवोषधगो वनस्पतगो मार्जगन्ताम् ऊर्ध्वागां दिशिज्ञः संवत्सरो यज्ञवदनमार्जगन्तां मदोदरादरेर्नागेभ्यो मार्जगन्ताम् ॐ अनोरणीयान् महतो महीयानात्मा गुहागां निगितो सुजन्तोः तमकृतं पश्यति वेतशोको धातुः प्रसादात् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्ताच्युतः समितः सप्त जिह्वात् सप्त इमे लोकाय रुचरन्ति प्राणा गुहासगां निगिताः सप्त सप्तान् अतः समुद्राग्रेषु सर्वेऽस्मान् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधघोरसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां शर्वप्राणां नगिशो मृगाणां सेना गृध्रा नागस्वधर्वणा नागं सोमपवित्रमत्येतिरेभन् वरुणाग्रमः विश्वक्सेनाग्रमः पुनःपाद्यं पुनरर्घ्यं पुनराचमनीयं समर्पयामि यथा सुखं यथास्तप्रतिष्ठापयामि सुवनार्थं क्षेमाय पुनरागमनाय च
निदत्तामदो जगत्तां स्वयं मृतये मृतागा ओम शेषमवाहयामि सहस्री शमवाहयामि अनन्तमवाहयामि नागराजमवाहयामि शेषागरमः गिरमासनं शेषागरमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि शेषागरमः पुण्यपुष्पैः पूजयामि शेषागरमः गृहोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ओम स्वस्ति नो अवमीतामस्विना भगस्वस्य देवेतरनर्वणः स्वस्थ पोषा सुरोधातर स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये एव ब्राह्मणे समं वस्तुवनस्य गस्पतिः बृहस्पतिं सर्वाकरं दुस्तये स्तग आदित्यासो भवन्तुनः विश्वे देवानो अद्याढुस्तये वैश्वानरो वसुरुग्नस्वस्तये देवा अमृतस्ते स्तनो रुद्रपात्रं हासः स्वस्तिमित्रा वरुणा स्वस्तिपद्ये रेवती स्वस्ति नगीन्द्रश्चाग्निश्च स्वस्ति नो ओदिते कृति स्वस्ति बन्धामनोचरेम सूर्या चन्द्रमसा आविव पुनर्दताग्नता जानता संगमेमहि स्वस्तगनं तार्क्षमविष्णे महद्दूतं वागसं देवतानाम् असुरग्नमिन्द्रसकं समत्स बृहद्यसो नावमिवारुहेम आं होम च माङ्गनस्त्यात्रयं मनसा चितार्क्षं प्रेतमानुशरणं प्रपद्ये सम्भादे शवयन्नोऽस्तु शुभकं शुभम्
वैवाकमोत्सकर्माङ्गमुपासनाग्नौ आखारं करिष्ये ॐ ये तोन्मिन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैर्धैर्वा वृद्धां शुद्ध आसीर्वा नमत्तो इन्द्रः शुद्धो न आगहि शुद्धः शुद्धाभिरोतिभिः शुद्धोरयं विहारिगा शुद्धोमवद्भिः सौम्यः मयि देवाद्यमनमागजन्तां मयि आशीरस्तु मयि देवहूतिः दैव्याहोतारावृन्तपूर्वेरिष्टास्यामतनुवा सुवीराः उद्दन्यमानमस्या अमेद्यमुपाप्मानजमानस्य गन्तो जमानजन्नो माता पृथिवी तोकसाता तत्सवदर्वरेण्यम्बर्घो देवस्य धीमहि दिगोगो न प्रचोदयात् घृतप्रतीको घृतयो निरग्ने घृतैः समिद्धो घृतमस्यान्नं घृतपृषस्त्वा श्रीतो वहन्ति घृतं पिबन्सि गजायक्षिदेवान् आयुर्दा अग्ने हविषोद्विषानो घृतप्रतीको घृतयो निरेधि घृतं पीत्वामृगार्गव्यं बुधेपुत्रवेक्षताजिमम् हृदयमन्यस्व स्वस्तिर्मन्यस्व देवसवितप्रसुवा तत्सवितर्वरेण्यम्बर्घो देवस्य धीमहि दिगोगो न प्रचोदयात् ॐ ब्रह्मजज्ञानं प्रथमं पुरस्तावसीमतस्तरुचो वेन आवह स बुद्न्यापमा अस्य विष्टाशश्च नुदश्च वः ॐ ब्रह्माणमावाहयामि प्रजापतिमवाहयामि हिरण्यगर्भमावाहयामि पितामहमावाहयामि ब्रह्मणे नमः इदमासनं सोमो धेनकं सोमो अर्वन्तमासकं सोमो वीरं कर्मण्यं ददातो साधन्यं विदत्यकं स्मितदस्मै ॐ सोमवाहयामि यज्ञाङ्गमावाहयामि इन्द्रमावाहयामि चन्द्रमावाहयामि सोमागिर्मः इदमासनं ब्रह्मसोमादिभ्यो नमः भाज्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमादिभ्यो नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमादिभ्यो नमः गुरोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्तन्नागस्य वृष्टेजमानोऽस्तु सप्तर्षीनागं सुकृतां मित्रलोकस्तत्रेवं यज्ञमानं च देहि ॐ प्रोक्ष पात्राधादावमाधाग पवित्रे स्तो वैष्णव्ये स्तो यज्ञे स्तो वायुपूते स्तो विष्णोर्मनसा पूते स्तो यज्ञस्य पावने स्तः दिवेत्वा अन्तरिक्षागत्वा पृथिव्यैत्वा कोषागत्वा आदित्यव्यञ्जनमसि पूर्णामृतन्त्वा स्तृणामि देवेभ्यः विष्णवे नमः विष्णोः स्तूपोऽसि इति प्राच्यां दक्षिणतो विष्णोः स्तूपोऽसि उत्तरतो विष्णोः स्तूपोऽसि पश्चिमतो विष्णोः स्तूपोऽसि परिस्तरणकूर्चेषु ॐ विष्णुमवाहयामि महाविष्णुमवाहयामि तदा विष्णुमवाहयामि ह्यापि नारायणमवाहयामि श्रुतासि घृतासि ध्रुवासि तारुणासि वानस्पत्यो देवेभ्यः सुन्दर्स्व पृथिव्यापो गृहीष्यामि ब्रह्मन्नपप्रणेष्यामि यजमानवाचं सोमापप्रणेष्यामि यजमानवाचं यच्छ प्रणययज्ञं देवतावर्धयत्तन्नागस्तुष्टेजमानोऽस्तु सप्तऋषीणागं सुकृतां मित्रलोकस्तत्रेवं यज्ञमानन्देहि ॐ प्रणय सकं साधयन्त्रः संविढन्तां विषपात्राणि देवगिज्यायै संविढन्तां विषपात्राणि देवगिज्यायै दक्षिणप्रणदो ब्राह्मणेन तीर्थेन प्रजामवाहयां ब्रह्माणमवाहयामि इन्द्रमवाहयामि अग्निमवाहयामि सोमवाहयामि अग्निमवाहयां सोमवाहयामि अग्निशोमानवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयां वसूनवाहयां मृतमवाहयामि रुद्राणवाहयामि आपौपस्पृश्याम् ॐ श्रीविष्णुमवाहयां बृहस्पतिमवाहयां मित्रमवाहयां वरुणमवाहयामि आदित्यानवाहयामि अश्विनमवाहयामि पूषणमवाहयामि कक्षमवाहयामि अक्षिते सोमवाहयामि औपासलिग्नमवाहयामि विस्मान् देवान् सर्वदेवानवाहयामि आज्यपात्रे ॐ प्रजापतिष्णुर्पामि वरुणेष्णुर्पामि इन्द्राष्णुर्पामि यज्ञेष्णुर्पामि सोमाष्णुर्पामि वसुभ्योष्णुर्पामि मरुद्योष्णुर्पामि रुद्रेभ्योष्णुर्पामि आपौपस्पृश्याम् ॐ श्रीविष्णुवेष्णुर्पामि बृहस्पतिष्णुर्पामि मित्राजिष्णुर्पामि वरुणाजिष्णुर्पामि आदित्येभ्योष्णुर्पामि अस्भ्यां कूष्णेष्णुर्पामि कक्षे सोमाष्णुर्पामि औपासज्ञेभ्यो देवेभ्यो सर्वदेवेभ्यो नृपामि आज्यं त्रिप्रदर्शयामि चरं त्रिप्रदर्शयामि अग्ने ज्योतिरसि समित स्वाहा अमृतमस्वारणमसि अन्तर्गं भक्षान्तरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातयः चित्पदस्थापनात् प्रचिद्गणभैतेन वसः सूर्यस्य तस्य विस्मः वाक्करस्थापनात् प्रचिद्गणभैतेन वसः सूर्यस्य तस्य विस्मः देवस्थासवितापनात् प्रचिद्गणभैतेन वसः सूर्यस्य तस्य विस्मः कलसम्पूर्णवा समितो गृहीत्वा
मूलाग्राभ्यां गदग्स्पर्शयित्वा अभ्यर्चाम् अक्षता आज्य चरुभिः इवामे अग्नैस्तनाम् इंद्राय नमः अग्नये नमः यमाय नमः निरुतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः उतवहाय नमः उतासरे नमः कृष्णवत्रे नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः यज्ञपुरुषाय नमः उदरमन्यस्व उदरमन्यस्व स्वस्तिरमन्यस्व देवसवितत्प्रसुवा ओम अयन्तगित्म आत्मदवेदस्तेनेद्यः सवर्तसवेर्दवर्तगतास्मान् तदयावत्सेनान्नाद्येन समेतय स्वाहा वायुव्यावाग्नेयान्तं प्रजापतये स्वाहा निरुत्यादीशानान्तमिन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपौपस्पृश्य श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्वभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा अक्षये सोमाय स्वाहा औपासयज्ञाय स्वाहा अग्निस्वेभ्यो देवेभ्य स्वाहा शवदेवेभ्य स्वाहा द्रव्याभिघार्याचरुं सावित्रा गृहीत्वा जह्वाव्यागतिर्ज्योति ओं भूस्वाहा ओं भुवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा अयुतेनमग्गुस्ता स्वस्तेनमग्गुस्ता देवसवितप्रासावीः प्राणानागम्य अस्यां भूतो सुनासुना वैवाहिकमहोत्सकन्माङ्गम् औपासनाग्नो आधारान्ते श्रलो विमन्त्रलोपे क्रियालोपे नियमलोपे श्रद्धालोपे कालविपर्यासे कर्मविपर्यासे सदोषप्रायश्चित्तार्थम् अथ वैष्णवतिर्होष्ये तिरुमन्यस्वा सहस्तिरमन्यस्वा देवसवितप्रसुवा ओं मतो देवा अपन्तुनागतो विष्णुभुजक्रमे पृथिव्या सुतताभिस्वाहा इदं विष्णुचक्रमे त्रेधानदे पदं समूढमस्य वागं सुरे स्वाहा त्रीणि पदाचक्रमे विष्णुर्गोपाधाभ्यः गोधर्माणिधारकन् स्वाहा विष्णो कर्माणि वसति यतो मतानि वस्पते इन्दस्य गज्जस्सका स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूरयः वियोजक्षरागुदग्गः स्वाहा तद्विप्रासो पण्यवो जाग्रवागं वस्सविन्दते विष्णोर्यत्परमं पदग्गः स्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा तेनमग्गस्ता तेनमग्गस्ता स्वस्तेनमग्गस्ता देवसवितप्रासावीः
प्रजापतिस्त्रियां यशः मुष्टयोर्दधात् सर्वं कामस्य तृप्तिमानन्दं तस्याग्ने भाजके हमा मोदप्रमोद आनन्दः सुमङ्गलीरियं वधूरिवागं समेतपश्यता सौभाग्यमस्मै दत्त्वायाधास्तं विपरेतनां इमान् तमिन्द्रमेड्वस्वपुत्रागं सुभगाङ्कुरो दशास्यान् पुत्रानादेहि पतिमेकादशं कृति अथवगवतो महापुरुषत्या भ्रियमाणस्य महाजलौकस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानां एकतमे पृथं व्यप्तेजो वागुराकाशमदहङ्कारव्यक्ताव्यक्तसप्तावरणीरामृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिश्रीवराह कूर्मानन्ताष्टदिग्गजो परिप्रतिष्ठितानाम् आतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानामूर्तभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अथो भागे महानालाघ्यमानस्य पणिराशिरसहस्रपनामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौमप्रतीकाख्य अष्टदिग्दन्ती शुण्डात्तण्डोत्तम्भिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेव परिविराजिते इन्द्राग्नीयमनिरतिवर्णवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोका लोकाचलवलगिते लवने क्षुदिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुसक्रोञ्जसाकसाल्मली पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयविन्द्यपारियात्राख्य सप्तकुलपर्वतविराजिते भारत किं पुरुषहरीरावृतभद्राश्वकेतुमाल हिरण्यकर्णकगुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकबस्ति पुन्नागन्धर्वसौम्यवर्णभरताख्य नवकण्डानां मध्ये भरतखण्डे महासरोरुहाकारपञ्चाशत्कोटियोजनविस्तीर्णभूमण्डले लक्षयोजनविस्तीर्णजम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ती कुरुक्षेत्रादिसमभूमध्यरेखाया पूर्वदिग्भागे मेरोर्दक्षिणे पार्श्वे श्री आदिवराहक्षेत्रे वेङ्कटाचले सकलदेवतासन्निधौ ममनेकजन्मसु निगजन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु प्रकसि प्रकाशे च आवर्त अनावर्त महापातकसमहृतक्षगार्धं दशपूर्वेषां दशापरेषां मध्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहिधामातपसङ्गातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरलोके निवासित्यर्थं द्विगुणीकृत अग्निष्टोमतरात्राप्तोर्याम शान्तवनवाजपेय पुण्डरीकाश्वमेधादि गतक्रतो पुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विधमोक्षफलसिद्ध्यर्थं श्रीविकणो मुनीन्द्रमतानुसारिभिः भृग्वादिर्मन्वदिष्टादिभिः दिव्यमहर्षिभिरुक्त गृह्यधर्मशास्त्र पुराणगतिप्रतिपादकन्यादानकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सुदर्शनपाञ्चजन्यकौमोदकीरन्दकशार्ङ्गादि दिव्यपञ्चायुधरस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकासभगवच्छास्त्रोक्तमार्गेण आङ्गेर्षभारगस्पत्य भारद्वाजत्रयारुषयप्रवरान्वित भारद्वासगोत्रोद्भवस्य पञ्चव्यूहविभेदेन प्रवर्तमानस्य परतत्त्वविभवव्यूह अन्तर्यामि अच्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गेश भारगस्पत्य भारद्वाजत्रयारुषयप्रवरान्वित भारद्वासगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणोऽख्यादिवशात्
उत्पत्तिस्थले कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राग आङ्गीर्ष भारगस्पत्य भारद्वाजत्रया ऋषय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य समस्तदेवता निकुटमकुटमनिगणविजृम्भित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राग आङ्गीर्ष भारगस्पत्य भारद्वाजत्रया ऋषय प्रवरान्वित भारद्वाजगोत्रोद्भवाग भक्तलोकपरिपालनाग किरीटहार केयूरदिव्याभरणभूषिताग श्रीवत्साङ्कितवक्षस्काग दिव्यकौस्तुभालङ्कृताग दिव्यपीताम्बरधराग दिव्यमाल्योर्शोभिताग प्रपन्नपारिजाताग निजावताराग स्वर्णगरुडवाहनारूढाग अचिन्त्याद्भुतनित्ययौवनस्वभावलावण्य तेजो रत्नाकराग सकलशाखाध्यायिनो अखिललोकपवित्रगोत्राग सुनक्षत्रे मकररासौ जाताग श्रीश्रीनिवासस्वामी परब्रह्मणे वराग भार्गवच्छमनाप्नुमानोविद्रपञ्चार्षयप्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं प्रातुनां सुराङ्गना संसेवितपाधारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीम् आनन्दगुणात्मकां मूलप्रकृतिरूपाम् उत्तरपौर्णिनक्षत्रे कन्यारासौ जातां भृगोः सङ्कल्पतनकां श्रीदेवी नाम्नीमिमां कन्यां वृणीमहे दास्यामि काश्यपावत्सारणैद्वत्रयार्षयप्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवितपाधारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीम् अत्यन्तसौन्दर्यवतीं बहुश्यामलाङ्गी रेवती नक्षत्रे मीनरासौ जातां कश्यपप्रजापतेः सङ्कल्पतनकां भूदेवी नाम्नीमिमां कन्यां वृणीमहे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणे युतां दास्यामष्टवेतव्यं ब्रह्मलोकजिगीषया कन्यां स्वलङ्कृतां सात्वीं शीलाकसमेधसे हेतोऽहं प्रगच्छामि धर्मकामार्थसिद्धये विश्वम्बरा सर्वभूता साक्षिणः सर्वदेवता इमां कन्यां प्रदास्यामि प्रीणातकमलापतिः कन्यादानमुहूर्तस्तु मुहूर्तोऽस्तु।
प्रजापतिः स्वामगं राजानमसृजत तन्त्रगो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। प्रजापतिः स्वामगं राजानमसृजत तन्त्रगो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री अरण्ये नमः माङ्गल्यधारणं करोमि। माङ्गल्यधारणमुहूर्तस्तु मुहूर्तोऽस्तु।
प्रासाभिः प्राणानागम्या अस्यां श्रुतौ श्रीनिवासमहोत्सकर्माङ्गम् औपासनाग्नौ सर्वहोमान्ते कवरः पुण्यातुष्टान्तः होमं करिष्ये अवतिरमन्यस्व उदयमन्यस्व सहस्तिरमन्यस्व देवसवितप्रसुवः ओं यतः सकर्मणो त्रिजमिद्वान् महाकरम् अग्नये स्वाहा अग्नये नाथाग स्वाहा अग्नयेन्नपतये स्वाहा प्रजापतये स्वाहा इन्द्राग स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रैवाष्टकं सर्वत्रैवानादिष्टमोष्मै स्वाहा अग्नये अष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा यन्म आत्मनो मिन्दापुदग्रस्तपुरः जदवेधावचर्षणि स्वाहा पुनरक्षरात् पुनरन्दोरधगस्पतिः पुनरसुरां वृक्षतमुक्षो स्वाहा इष्टेभ्य स्वाहा वृदनष्टेभ्य स्वाहा बेहसं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा दैवीभ्य स्वाहा तनोभ्य स्वाहा हृद्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा ओं येदो औषधिधीमहि स्वाहा समदसी तेजोमगिदेहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धीमहि प्राणान्मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा ओम अग्निर्भक्तग् स्वाहा वेदर्भक्तग् स्वाहा द्योर्भक्तग् स्वाहा पृथिवीभक्तग् स्वाहा अग्निर्जीर्णग् स्वाहा वेदर्जीर्णग् स्वाहा द्यौर्जीर्णग् स्वाहा पृथिवीजीर्णग् स्वाहा ओम सप्तदे अग्ने समिधः सप्तजिह्वा सप्तऋतयः सप्तधामप्रजानि सप्तहोत्रा आहुषात्वा निदन्ते सप्तयोनीराप्रणस्व तेन स्वाहा उदानविद्वाननष्टभृतेन ओर्नमाकृतिञ्जुहो विमनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्राय दहोमि स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो द्यौस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्तृप्यन्ताम् ओषधनस्पतिगन्धर्वाप्सस्य दृप्यन्तान् अवतेरमग्रस्तान् देवसवितप्रासावि दक्षिण उत्तरदावायतान् देवताभ्यो नमः यथास्कम्बदास्तवतिष्ठाप्यानि सुमनार्थं क्षेमाय पुनरागमनाय च पवित्रं मे भूयाः पूर्णं मे भूया सर्वसन्मे भूया सर्वं मे भूया अक्षरमक्षतेजहोमि अक्षरमे क्षेत्राः राज्यां दक्षिणागां मधीच्यां प्रतीच्याम् ऊर्ध्वागाम् अधरागां माध्यन्ताम् पश्चिमदः परिधुपनगा दक्षिणदः परिधुपनगा उत्तरदः परिधुपनगा पश्चिमतो विष्णोः सदनमसि दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि सर्वान् प्रसमोह्य गन्धिं विसृज्य अद्विप्रोक्ष्य आप्याघन्तामृतजहोति आप्याघन्तामापवोषधगोमृतां वसतिगच्छति गच्छतो न मुष्टिमेरगस्वाहा सुद्यन्तां देवसदनकं सुद्यन्तां देवसदनं भूतिस्माते लपते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः त्रिगाकुशं जमदग्ने कश्यपस्य त्रिगाकुशं यद्देवानां त्रिगाकुशं तन्मे अस्तु त्रिगाकुशं दीर्घायुत्वागा फलागा सतागा सतञ्च वर्तसे त्रिगाकुशं भूतिस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमाकृतयोर्भूतिः आदित्यः सोमो नमः त्रयायुषं जपदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषं दीर्घायुत्वागा फलागा सदागां सदञ्चवर्तसे त्रयायुषम् आपोविष्टावगाववस्थानभूत्यसातना महेरणाय चक्षसे आपो जनिगता जनः यत्ते अग्ने तेजस्ते नाहं तेजस्वी भूया संवित्ते यत्ते अग्ने हरस्ते नाहं हरस्ये भूयासं मन्त्रहीनं क्रियाहीनं भक्तिहीनं उदासना तत्कृतमयाजपूर्णं तदस्ते सा चित्ता यशानि होमकर्मात्मकानि वै कान तेषामशेषेण कृष्णान् स्फुरणं परं कायेन वाचा मध्येन्द्रियेण बुद्ध्यात्मना कृते स्वभावात् नारायणायेति समर्पयामि सर्वं श्री श्रीनिवासार्पणमस्तु ब्रह्मणे नमः सोमाय नमः पुनः पाद्यं पुनर्घ्यं प्रदाचनं समर्पयामि यदास्कमदास्वामिष्टाभयां भवनात्मक्षेमाय समर्पयामि अग्नये नमः आज्योपहारं समर्पयामि अग्नये नमः आदित्यवगच्छ
तत्सब्रह्मार्पणमस्तु सर्वं श्री श्रीभुवनीला समेत श्री श्रीनिवासार्पणमस्तु। పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పెండ్లి
సిగ్గుబడి పెండ్లి కూతురు పేరంటాండ్ల నడిమి పెండ్లి కూతురు విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే